नवमे अध्याये हा भगवान् ज्ञानविज्ञानविषये एव अधिकं वदति नवमे अध्याये। सप्तमे अध्याये अपि प्रारम्भः जातः ज्ञानं किं विज्ञानं किं। परन्तु अधुना नवमे अध्याये अम्, अ, ज्ञानम् इत्युक्ते परा प्रकृति, अज्ञानम् इत्युक्ते अपरा प्रकृति। प्रकृतिः अस्ति। ज्ञानं ये जनाः सर्वाणि कर्माणि निष्कामभावनया कुर्वन्ति तेषां कृते एव मोक्षप्राप्ति भवति इति उक्त्वा भगवान् वदति अहम् अधिभूतम् अधिदैवम् अधिज्ञानं सर्वम् अहम् एव। विज्ञानं मध्ये किम् अस्ति? विज्ञानमध्ये अस्ति भौतिकशास्त्र, रसायनशास्त्र, तथा जीवशास्त्राणि। परन्तु ज्ञान मूलतत्त्वस्य ज्ञानमस्ति। एषा सृष्टिः कथम् अभवत् इति ज्ञानम् अस्ति। परा प्रकृतेः ज्ञानम् अस्ति। यथार्थं ज्ञानं सर्वे जनाः नास्ति। भगवतः यथार्थं ज्ञानं ज्ञात्वा वयं तदनन्तरं भक्ति आवश्यकी। भक्त्या किमर्थं ज्ञानम् अस्ति किन्तु निर्गुणरूपस्य अनुभूति नास्ति। बहु विरला अनुभूति। अतः भक्ति, सगुणरूपस्य भक्ति एव करणीया। तदनन्तरं मुख्य किम् अस्ति? गीतायाः मुख्य विषयमस्ति कर्मयोगः। कर्मयोगः कथं करणीयः तत्तु ज्ञान यथार्थं ज्ञानं वयं प्राप्नुयुः। तदनन्तरं भक्त्या वयं भगवतः चिन्तनं कुर्युः। तदनन्तरं कर्म निष्कामभावनया यदा वयं कुर्मः करिष्यामः तदा एव अस्माकं जीवने प्रगति तथा मोक्षप्राप्ति भविष्यति, भवितुम् अर्हति। अतः अधुना एतस्य विषयस्य यत् नवमे अध्याये अस्ति तदस्ति भिन्नं भिन्नं विचारः मतः सन्ति। कपिलमुनिना सांख्यशास्त्र अस्ति। तथा ते वदति अद्वैत द्वैत अस्ति। भिन्नं भिन्नं सगुणरूपः कृष्णस्य सगुणरूपः अस्ति। सः भिन्नः अस्माकं शरीरे यत् वसति तद् आत्मा भिन्नः इति अस्ति। परन्तु गीतायाः तत्त्वज्ञानम् अस्ति कि मूलतत्त्वं ब्रह्मतत्त्वं किं? ब्रह्मतत्त्वं जगति सर्वत्र अणुरेणुमध्ये वसति अस्ति। अतः अद्वैततत्त्वज्ञान गीतायाः अद्वैततत्त्वज्ञान एव
वयं अ, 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 किं ब्रह्मतत्त्वं किम् अक्षरम् अव्ययम् एकजिनसी मूलतत्त्वं किम् आदौ सृष्टेः निर्माणात् पूर्वं अ, किम् आसीत् तदनन्तरं प्रकृतेः पुरुषः प्रकृति अम, तत् भिन्नं नास्ति पुरुषात् प्रकृतिः निर्माणम् अभवत् प्रकृतेः निर्माणम् अभवत् तदनन्तरं त्रिगुणात्मका प्रकृति या अस्ति सत्वगुणतम इति निर्जीवसृष्टि या अस्ति निर्जीवसृष्टिमध्ये तमोगुणः एव तमोगुणस्य आधिक्यं सजीवसृष्टिमध्ये सत्वगुणस्य आधिक्यं तेषु अपि मनुष्य मनुष्यजन्मः यदा सत्वगुणस्य अधिकं बहु अस्ति तदा एव मनुष्यजन्मः भवति परन्तु एतत् प्रकृतेः सत्वगुणतम इति गुणस्य अधिकतर आधिक्यं न्यूनम् इति कारणात् प्रकृति किं करोति एतत् जगतः निर्माणम् अभवत् अतः परन्तु प्रकृति भिन्नः नास्ति पुरुषस्य अध्यक्षता अस्ति सः अस्ति अतः प्रकृतेः निर्माणम् अभवत् प्रकृति पुरुषः भिन्नत्वं नास्ति इति गीतायाः मतः तत्त्वमस्ति परन्तु एतत् सर्वं किं भिन्नं मतं बहवः विचारवन्तः सांख्यशास्त्र वा अद्वैततत्त्वज्ञानी ये तत्त्वज्ञानिनः ये सन्ति तस्य भिन्नं विचारम् अस्ति अतः वयं किं कुर्मः बुद्धिसामर्थ्यं महत्त्वपूर्णमस्ति वयं यदा कर्म कुर्वन्ति तदा तद् पृष्ठतः अस्माकं विचारं किम् अस्ति एतत् महत्त्वपूर्णमस्ति महोदय तदनन्तरं बहवः श्लोकाः सन्ति परन्तु मोठी गाडी टाकली तिथे करता का नाही काही गाडी लवकर मिळावी म्हणून निशा कुलकर्णी पोरं सध्या कॉलेज बुडवतीये कॉलेज बंद केलं यायला खूप निशा भगिनी अत्रावधानं भवेत् वदतु महोदय सगुणरूपस्य भक्ति वयं कुर्युः परन्तु सामान्य अस्माकं सदृशं जनाः सगुणरूपस्य भक्ति आवश्यकी अस्ति किमर्थं वयं निर्गुणरूपस्य विचारः तथा तस्य अनुभूति प्राप्तुं न शक्नुमः अतः बहवः जनाः तत्र सन्ति ये वदन्ति कृष्णः तु केवलं एकः व्यक्तिः
कोऽपि देवत्व नास्ति। रामः एकः व्यक्तिः। इदं बहवः जनाः ये आसुरी वा सद्गुणी नास्ति, ते तेषां कृते तु एषः एव विचाराः विचारः अस्ति। परन्तु सज्जनः सत्त्वगुणी जनाः अन्यत् विचारम् अस्ति। ते सर्वदा चिन्तयन्ति कि कृष्णः व्यक्ति नास्ति, सः केवलम् अवतारः आसीत्। अतः रामः कृष्णः ते भजन्ति, अनन्य भावनया भजन्ति। महोदय, एतदेव अहं अरे न, भवती सम्यक् उक्तवती। सर्वं भवत्याः अवगमनं सम्यक् अस्ति। सङ्कल्पना स्पष्टा अस्ति इति दृश्यते। किञ्चित् भाषायाः शुद्धता आवश्यकी। आम्। एतदेव, अन्यथा सङ्कल्पना तु स्पष्टा कृता अस्ति भवत्या। सम्यक् अस्ति एतत् सर्वं। नवमे अध्याये केवलं तत्र नवमाध्यायस्य प्रारम्भः किमर्थं जातः, तत्र महत्त्वं किम् अस्ति नवमे अध्याये इति किञ्चित् वदामि। तर्हि सप्तमे अध्याये ज्ञानविज्ञानविषये भगवान् वक्तुं प्रारम्भं करोति। सप्तमे अध्याये तत्र ज्ञानं किं विज्ञानं किं भवती सम्यक् उक्तवती। ज्ञानं किं विज्ञानं किम् इति, परा प्रकृति अपरा प्रकृति इति। अपरा प्रकृति मध्ये सर्वं यदस्ति प्रकृतेः कारणात् यः विस्तारः अभवत् सृष्टेः, तत्सर्वम् अपरा प्रकृतिमध्ये। तत्सर्वं तस्य अध्ययनम् इति सर्वं तु शास्त्राणाम् अध्ययनं। सर्वाणि आधुनिकानि शास्त्राणि वा अन्यशास्त्राणि तत् अपरा प्रकृतिमध्ये अस्ति। अस्माकं बुद्धिः अपि अपरा प्रकृतिमध्ये एव अस्ति। तर्हि बुद्धिः अपि तस्य चिन्तनं कर्तुं न शक्नोति यत् परा प्रकृतिमध्ये अस्ति, तस्य परे अस्ति तत्सर्वम्। अतः तस्य यत् भगवतः मूलं स्वरूपं यत् अस्ति, ब्रह्मतत्त्वं, मूलं ब्रह्मतत्त्वं, तस्य चिन्तनं क्लेशाय भवति सर्वेषां कृते। तत् मूलं यत् निर्गुणं रूपम् अस्ति, भवती अपि सम्यक् उक्तवती एतत्। तर्हि निर्गुणं यत् अस्ति स्वरूपं, रूपं, मूलं, तस्य चिन्तनं सर्वेषां जनानां कृते अशक्यं तस्य। अतः सगुणरूपस्य भक्ति इति विषयः अत्र आगतः। तर्हि सर्वसामान्यजनानां कृते किं, यद् केवलं बुद्धिगम्यं यदस्ति तत् सर्वसामान्यजनानां कृते न शक्यं। यदि भगवत् अस्माकं मूलः, भवती अपि सम्यक् एतद् उक्तवती, मूलः विषयः अस्ति कर्मयोगः। फलाशां त्यक्त्वा कर्मयोगः आचरणीयः। किन्तु तदर्थं किम् आवश्यकमस्ति, बुद्धिः समा भवेत्, युक्ता भवेत्। किन्तु केन सह युक्ता, तर्हि तस्य भगवतः स्वरूपम् आवश्यकमस्ति, ज्ञानमूलकम् आवश्यकं। तर्हि ज्ञानम् आवश्यकं। तर्हि ज्ञानं कथं प्राप्यते, तत्तु बुद्धिगम्यं नास्ति, बुद्धिगम्यमेव अस्ति। सर्वेषां कृते तत् स्वरूपं क्लेशाय। अतः किं करणीयं, कस्य चिन्तनं करणीयं, तस्य यदि अस्माकं पुरतः किमपि नास्ति, तस्य चिन्तनं पूजनं कथं शक्यम्। अतः तस्य रूपमपि स्वीकर्तुं शक्नुमः। तर्हि श्रीकृष्णः वा श्रीरामः, एते सर्वे एतानि सर्वाणि सगुणरूपाणि, भगवतः एव सगुणरूपाणि। तर्हि तत्र पूजनं कृत्वा श्रीकृष्णस्य वा सगुणरूपस्य पूजनं कृत्वा प्रतीकरूपेण केवलं स्थाप्य, एतत् प्रतीकमस्ति, एतत् महत्त्वपूर्णमस्ति, तत् मनसि भवेत्, एतत् प्रतीकमस्ति केवलम् इति। यथा ये भवती सम्यक् उक्तवती, ये राक्षसी जनाः, असुरा जनाः, ते न चिन्तयन्ति, ते ज्ञातुं न शक्नुवन्ति एतत्। ते भगवतः स्वरूपं न जानन्ति। ते केवलं व्यक्तिरूपेण एव पश्यति श्रीकृष्णं, प्रभुरामं। ते
व्यक्तिरूपेण एव पश्यन्ति, तेषाम् अवहेलनं कुर्वन्ति, तेषां पूजनं न कुर्वन्ति। किन्तु ये जनाः भक्ताः ते सर्वे निरन्तरं भगवतः चिन्तनं कुर्वन्ति। भगवतः चिन्तनम् इत्युक्ते केवलं स्वरूपं प्रतीकम् अस्माकं पुरतः मूर्तिरूपेण अस्ति, किन्तु मूलं चिन्तनं तु तद् ब्रह्मतत्त्वस्य एव अस्ति। तद् मूलं ब्रह्मतत्त्वम् एकमेव अस्ति, तस्य चिन्तनमेव अस्ति। अतः पुनः भगवान् अत्रापि स्पष्टीकरोति कि सर्वत्र मम एव अंशः सर्वत्र अस्ति, अहमेव सर्वत्र अस्मि इति। पुनः तत्र यत् सप्तमे अध्याये प्रारम्भः जातः, तत्र किम् उक्तवान् तर्हि परा प्रकृतिः अस्ति वा पुरुष मूलं ब्रह्मतत्त्वं पुरुषः यः अस्ति, तस्य अध्यक्षेण केवलं सः किमपि न करोति, सः कारयति, तर्हि प्रकृतिः सर्वं करोति। तर्हि एतत् सर्वं तस्य अध्यक्षता अस्ति, तत्र तेन एव प्रकृतिः सर्वं करोति। पुनः प्रकृतेः यदा प्रारम्भः भवति सृष्टेः कल्पादौ, तदा सर्वाणि भूतानि प्रकृत्याः एव आगच्छन्ति। पुनः प्रकृतिमध्ये एव विलयः भवति कल्पक्षये। एतत् सर्वं प्रकृतेः कारणात् सर्वं भवति। तत् अस्ति माया वा प्रकृति वा अज्ञानं। तत् यत् सर्वं यत् मूलमस्ति तदेव ब्रह्मतत्त्वम् एकमेव अस्ति। तर्हि तस्मिन्नेव सर्वाणि भूतानि सन्ति। सर्वाणि भूतानि मत्स्थानि एव इत्युक्ते, मत्स्थानि इत्युक्ते तद् ब्रह्मतत्त्वं यद् अस्ति तस्मिन्नेव सर्वाणि भूतानि सन्ति। किन्तु तत्तु कल्पादौ भवति, अनन्तरं कल्पक्षये पुनः भूतानि एव न सन्ति। अतः ते सन्ति अपि न सन्ति अपि इति भगवान् किञ्चित् स्वस्य ज्ञानस्य विषये एव उक्तवान् आदौ। अनन्तरं सर्वं किमर्थं सर्वे जनाः ज्ञातुं न शक्नुवन्ति, तनुमाश्रितं मानुषीं तनुमाश्रितं ते न जानन्ति। किमर्थं? ते ज्ञानं नास्ति, बुद्धिगम्यम् अस्ति, अतः ते ज्ञातुं न शक्नुवन्ति। किन्तु यदि ज्ञातुं स्वयं न ज्ञातुं शक्नुवन्ति, तर्हि कुत्रचित् तु विश्वासः आवश्यकः, भक्ति आवश्यकी। अतः भक्तिविषयः आगतः। तर्हि अत्र एतस्य चिन्तनम् अशक्यं, योग्यं, सर्वेषां कृते न शक्यं। किन्तु तर्हि तत्र जनद्वयं भवति। केचन जनाः मम कृते न शक्यम् इति न चिन्तनं न कुर्वन्ति, ते चिन्तयन्ति एतत् नास्ति एव। ते नास्तिकाः जनाः, ते असुरी जनाः। किन्तु ये उत्तमाः जनाः भक्ताः, ते किं चिन्तयन्ति, यद्यपि मम सामर्थ्यं भगवतः मूलं स्वरूपं ज्ञातुं मम सामर्थ्यं नास्ति, बुद्धेः सामर्थ्यं नास्ति, तथापि मम विश्वासः अस्ति, श्रद्धा अस्ति कि तत्र भगवान् अस्ति एव। तस्य भजनं कीर्तनं मया करणीयं, तस्य स्मरणं नित्यं मया करणीयम् इति ते चिन्तयन्ति। तद् महत्त्वपूर्णमस्ति, श्रद्धा आवश्यकी अस्ति इति महत्त्वपूर्णः विषयः नवमे अध्याये आगच्छति। श्रद्धा महत्त्वपूर्णा अस्ति, भक्ति महत्त्वपूर्णा अस्ति। किमर्थं महत्त्वपूर्णा अस्ति? यद्यपि अस्माकं बुद्धेः सामर्थ्यं नास्ति, सर्वे यदि ज्ञानं प्राप्तुम् अस्माकं बुद्धिः तादृशी तीक्ष्णा अस्ति तर्हि उत्तमं। किन्तु सर्वेषां मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये, यततामपि सिद्धानां कश्चित् मे वेत्ति तत्त्वतः। भगवान् स्वयं वदति कि ये लक्ष जनाः प्रयत्नं कुर्वन्ति, तेषु केवलम् एकः ज्ञातुं शक्नोति भगवतः मूलं स्वरूपं। ज्ञानेश्वरः इव केचन जनाः एव ज्ञातुं शक्नुवन्ति। सर्वसामान्य अहमिव वा अस्माकमिव ये जनाः सन्ति, तेषां बुद्धिसामर्थ्यं तादृशं नास्ति, अस्माकं ज्ञानं तादृशं गन्तुं न शक्नोति। अतः तावत् यदि अस्माकं ज्ञानं न गन्तुं शक्नोति तर्हि अस्माभिः किं करणीयं? तर्हि अतः सुलभः मार्गः अस्माकं कृते अपि आवश्यकः। अतः भगवान् अत्र सुलभं मार्गं दर्शयति। यत्र यद्यपि भवतः बुद्धिसामर्थ्यं नास्ति, तथापि बुद्धेः एकं सामर्थ्यम् अस्ति, विश्वासः, श्रद्धा, भक्ति इति
कर्तुं शक्नोति बुद्धिः। अतः तत्र विश्वासः करणीयः, भक्त्या करणीयम्, एतत् सर्वं भक्त्या करणीयं। तत्र एतत् चिन्तनम् आवश्यकमस्ति कि सर्वत्र भगवान् एव अस्ति, तेन एव सर्वमस्ति। यद्यदहं करोमि, यस्य यत्र तत्र देवताः भिन्नाः भिन्नाः भवन्ति, किन्तु यस्य पूजनम् अहं करोमि तत् अन्तिमपर्यन्तं तु एकमेव परमेश्वरः अस्ति, एकः एव। तत्र एकमेव ब्रह्मतत्त्वमस्ति, तत्र एव सर्वं गच्छति इति भावः अपि महत्त्वपूर्णः अस्ति। अतः पुनः तस्य यत् पूजनम् अहं करोमि, भक्तिम् अहं करोमि, तत् सर्वं फलाशां त्यक्त्वा करणीयम्। अन्यथा फलाशां स्वीकृत्य ये कुर्वन्ति किमपि आवश्यकम्, अतः ये भक्तिं कुर्वन्ति तेषां कृते अपि भगवान् प्रसन्नः भवति, ददाति, किन्तु तत् नित्यं नास्ति, तद् अक्षयं नास्ति। स्वर्गप्राप्तिः भवति, तेन स्वर्गप्राप्तिनन्तरं पुनः पुण्यक्षया भवति, तदा पुनः पुनरागमनं भवति। पुनर्जन्म पुनर्जन्म गमनागमनं भवति, मोक्षप्राप्तिः न भवति, ब्रह्मतत्त्वेन सह मेलनं न भवति। अतः ये जनाः एतत् सर्वम् उक्त्वा, अतः भगवान् वदति कि एतत् सर्वं एतस्य ज्ञानम् आवश्यकम्। अहमेव सर्वयज्ञानां भोक्ता, अहमेव प्रभुः। ये मम कृते ये तत्त्वतः जानन्ति तेषां कृते एव, ये न जानन्ति तेषां कृते मोक्षप्राप्तिः न भवति। स्वर्गप्राप्तिपर्यन्तं सर्वं शक्यं। यद्यत् ते अपि उत्तमाः जनाः, ते पूजनं कुर्वन्ति, भजनं कुर्वन्ति, ते सुराः न असुराः। असुराः जनाः तेषां गतिः तु निश्चिता, नरकयातना एव तेषां कृते भविष्यति। किन्तु ये उत्तमाः जनाः तेषां कृते स्वर्गप्राप्तिः भवति, किन्तु मोक्षप्राप्तिः न भवति। तर्हि श्रद्धया ते यद्यत् कुर्वन्ति, किन्तु सा श्रद्धा अपि निष्काम भवेत्। निष्काम न भवति, किमपि कामया भवति तर्हि तस्य मोक्षप्राप्त्यर्थम् अवरोधः भवति, तस्य कर्मणः बन्धनं भवति। किन्तु तत्र किं पद्धतिः न महत्त्वपूर्णा। श्रद्धा अपि सात्विकी तामसी। तत्तु अग्रे आगच्छति 18 अध्याये, तत् अनन्तरम् अस्ति। अत्र केवलं श्रद्धाविषये वदति, एतत् सर्वम् आवश्यकं। पुनः श्रद्धया यत् करोति पूर्णतया, तत्र किं ददाति इति न महत्त्वपूर्णं। पत्रं पुष्पं फलं किमपि, तस्य तत् क्रियाविशेषबहुला विषयः नास्ति। क्रियाविशेषम् अत्र एव किं दक्षिणे दिशे एव स्थापनीयम्, एतदेव स्थापनीयम्, अस्मिन् दिने एव स्थापनीयम्, अस्मिन् क्षणे एव स्थापनं, तत् सर्वं जनाः तत्रैव व्यग्राः भवन्ति। तद् अस्ति एव, किन्तु तस्य मूलं तत्त्वं किम् एतत् महत्त्वपूर्णमस्ति। तस्य अवगमनम् आवश्यकं। तेन भगवान् स्वयम् एकः एव, सः यज्ञानां भोक्ता, सः एव अहं यद्यत् करोमि तस्य कृते एव करोमि इति भावः महत्त्वपूर्णः अस्ति। एतद् यदि करोति तर्हि तस्य बन्धनं न भवति। भक्त्या तस्य आदिनं चिन्तनं कृत्वा यः कर्मयोगम् आचरति इति पुनः महत्त्वपूर्णः। कर्मयोगः आचरणीयः। केवलं भक्ति इत्युक्ते आदिनं मन्दिरम् उपविश्य भजनं कीर्तनम् इति भक्तिः नास्ति। तत् केवलं क्रियाविशेषः अस्ति, किमपि तु क्रिया अस्ति केवलम्। आदिनं तत्र कोऽपि कवि मन्दिरमपि कदापि न गच्छति, किन्तु भगवतः स्मरणं नित्यं करोति श्रद्धया, सा भक्तिः अस्ति। भगवतः स्मरणं नित्यम् आवश्यकं। तर्हि एतत् सर्वेषां कृते उपलब्धमस्ति, न केवलं विशिष्टजाति कृते एव, विशिष्टजनानां कृते एतद् अस्ति इति नास्ति। सर्वेषां कृते एषः मार्गः दत्तः अस्ति। तर्हि भगवान् स्वयं वदति कि मम चिन्तनं नित्यं करोतु, मम विषये चिन्तनं कृत्वा मां शरणम् आगच्छतु। सर्वं मम कृते इत्युक्ते भगवतः कृते सर्वं भगवतः चिन्तनं नित्यं कृत्वा यत् नियतं कर्म भगवतः कृते दत्तमस्ति तत् नित्यं करोतु। तादृशी भक्ति अपेक्षिता अस्ति इति भक्तियोगः अत्र भक्तिविषये उक्तमस्ति। धन्यवाद महोदय। अग्रे 8मोऽध्यायः कोऽपि न स्वीकृतः।
आचार्य हा सप्तमाध्यायस्य सारः अहं वदामि। हा वदतु। षष्ठे अध्याये भगवान् अर्जुनम् अवदत् योगी भव। अनन्तरं सा ज्ञानविज्ञानस्य महिमा कथयति। सप्तमाध्यायस्य नाम ज्ञानविज्ञानयोगः अस्ति। अस्मिन् विश्वे अनेक विनाशकारकाः पदार्थाः सन्ति। तेषु सर्वेषु एक एव अविनाशी परमेश्वरः व्याप्तः अस्ति। एतद् ज्ञानः यद् ज्ञात्वा संसारे अन्यद् ज्ञातव्यं न अवशिष्यते। अनुभवसहितं परमात्म ज्ञानं महत्वपूर्ण अस्ति। तद् ज्ञानविज्ञानस्य वर्णनम् अस्य अध्यायस्य विषयः अस्ति। बहुषु मानवेषु कोऽपि सिद्ध्यर्थं प्रयत्नं करोति। तेषु अपि कश्चित् एव भगवन्तं ज्ञातुं शक्नोति। पृथिवी जलम् अग्नि वायु आकाशः मनः बुद्धिः अहंकारः च इति प्रकृतिः अष्टभिः प्रकारैः भिन्नाः अस्ति। इयं संसारबन्धनात्मिका अस्ति। अस्याः अपेक्षया अन्या भगवतः प्रकृतिः अस्ति। सा परां प्रकृति यया इदं जगत् धार्यते। भगवान् जगतः प्रभवः तथा प्रलयः। चराचरे सर्वत्र तस्य अस्तित्वं वयं द्रष्टुं शक्नुमः। भगवान् वदति अहम् उदकेषु माधुर्यं चन्द्रसूर्ययोः कान्ति सर्ववेदेषु ओंकारः आकाशे ध्वनिः मानवेषु पुरुषत्वम् अस्मि। तात्पर्य गन्धः तेजः तपः तथा भूतानां बीजं बुद्धिः ये सर्वाः भगवतः एव अस्ति। सूक्ष्मत्वं तथा व्यापकत्वं परमात्मा एव अस्ति। सत्वरजतमात् उत्पन्नाः शमदमादयः दर्पद्वेषः च शोकमोहादयः भावाः सन्ति। ते सर्वेपि भगवतः एव जाताः। तथापि भगवान् तेषु अधीनः नास्ति। ते सर्वे भगवती अधीनाः सन्ति। ज्ञानेश्वरी ग्रन्थे मायानद्यां रूपकः अस्ति। भगवतः मायाशक्ति लङ्घयितुम् अशक्या अस्ति। ये भक्ताः भगवन्तं शरणम् आगच्छन्ति ते अवश्यं मायां लङ्घयितुं शक्नुवन्ति। राक्षसानां स्वभावं प्राप्तः अविवेकिनः भगवन्तं न भजन्ति। तत् के परमेश्वरं भजन्ते? आर्तः जिज्ञासु धनाभिलाषी ज्ञानी च एते चतुर्विधाः पुण्यकर्माणः परमेश्वरं भजन्ते। तेषां ज्ञानी भक्तः परमेश्वरम् अतीव प्रियः अस्ति। असंख्यानां जन्मानां समाप्तौ सत्यां सर्वमपि एतत् वासुदेवः इति जानन् ज्ञानयुक्तः भगवन्तं प्राप्नोति। केचन जनाः परमेश्वरं विहाय अन्याः देवताः भजन्ते। अल्पमतीनां भक्तानां फलं विनाशी भवति। ये परमेश्वरम् आराध्यन्ति ते तु भगवन्तं प्राप्नुवन्ति। अविवेकिनः जनाः भगवतः स्वरूपं न जानन्ति। योगमाया समावृतः भगवन्तं सर्वस्य न प्रकाशः। भगवान् सर्वस्य ज्ञानविषयः न भवति इति माध्वमतम् अस्ति।
समतीतानि वर्तमानानि च भविष्याणि भूतानि भगवान् जानाति परमेश्वरं तु कश्चन न जानाति इच्छा द्वेषः सुख दुःखस्य द्वन्द्वेन तथा मोहा जनाः भगवन्तं न जानन्ति ये दृढव्रताः भगवन्तं भजन्ते तथा जरामरण मोक्षाय ये यतन्ति ते तत् ब्रह्म कृष्णम् अध्यात्मं च समस्तं कर्म विदुः साधिभूतादिदैवं च साधियज्ञं भगवन्तं ये अन्तिम समये अपि विदुः ते भगवन्तं प्राप्नुवन्ति ज्ञानस्य आवश्यकता अधिकः अस्ति एवं च अस्मिन् सप्तमे अध्याये ज्ञानविज्ञानयोः अर्थः प्रकृतिस्वरूपं भगवतः व्यापकत्वं जनानाम् अज्ञानः तथा भगवतः ज्ञातारं केचन वर्णनम् अस्ति। धन्यवाद। सम्यक् सम्यक् उत्तमं सर्वं तु स्पष्टं कृतमस्ति भवत्या। तत्र ज्ञानविज्ञानविषये अत्र विषयः आगतः सप्तमे अध्याये किमर्थम् आगतः तस्य विषये बहुवारं वयम् उक्तवान्। तत्र मूलः विषयः अस्ति कर्मयोगः। कर्मयोगस्य आचरणार्थं तत्र आवश्यकता अस्ति बुद्धेः समता समबुद्धि इत्युक्ते तस्य कृते भगवतः मूलं स्वरूपम् अपि तस्य ज्ञानम् आवश्यकमस्ति। ज्ञानमूलकम् अस्ति एतद् आवश्यकम्। अतः ज्ञानस्य विषये अत्र भगवान् षष्ठे अध्याये अन्तिमे श्लोके वदति किं मम भक्तिं करोतु इति यदा भगवान् तत्र वदति श्रद्धावान् भूत्वा मम एव मया सह युक्तः भवतु इति अन्तिमे अस्ति। तर्हि मया सह इत्युक्ते अहं कः इति तत्र वक्तव्यमस्ति। मया सह युक्ता भवतु मम भक्तिं करोतु इति सर्वं तु मम अहं कः मम स्वरूपं किं तदावश्यकं तस्य विषये। अतः सप्तमाध्यायस्य प्रारम्भः कृतः ज्ञानं तथा विज्ञानं। तर्हि ज्ञानम् इत्युक्ते तस्य विषये यत् भगवतः स्वरूपं यदस्ति तदस्ति ज्ञानम्। अन्यत् सर्वं प्रकृतेः विषये तदस्ति सर्वं तु विज्ञानं। तर्हि ज्ञानं तथा विज्ञानं विषये यः जानाति सः सर्वं जानाति इति भगवतः कथनमस्ति। अतः स्वस्य प्रथमं तु स्वस्य रूपम् उक्त्वा तत्र या अपरा प्रकृतिः अस्ति तस्य वर्णनं करोति। अपरा प्रकृतिमध्ये किं किम् अस्ति तर्हि 25 तत्त्वानि कानि कानि इति विषये अत्र गृहीतमस्ति। एतत् सर्वम् अत्र स्पष्टतया अत्र वर्णनं नास्ति, किन्तु इदानीं सर्वं तु न शक्यं, किन्तु तत् गृहीतमस्ति कि भवन्तः सर्वे जानन्ति 25 तत्त्वानि कानि इति। तर्हि तत्र पुरुषः अस्ति, अनन्तरं प्रकृतितः 4 प्रकृति मिलित्वा 24 तत्त्वानि अनन्तरमस्ति। एकं तु मूलं 25 तत्त्वमस्ति ब्रह्मतत्त्वं मूलं तत्त्वम्। अनन्तरं ततः एव एषा माया वा प्रकृतिः आगच्छति। तत्र प्रकृति इति 24तमं तत्त्वं। ततः बुद्धि अहङ्कारः 5 तन्मात्रा 5 महाभूतानि अनन्तरं 5 ज्ञानेन्द्रियाणि 5 कर्मेन्द्रियाणि आदि सर्वम् आगत्य प्रकृतेः विस्तारः भवति। तर्हि एतस्य सर्वाणि भूतानि यत् सन्ति तेषां योनि इत्युक्ते निर्माणस्थानम् एकमेव अस्ति, तदस्ति भगवान् एव। ततः एव सर्वस्य जगतः निर्माता तथा प्रलयकर्ता सर्वम् एकः परमात्मा एव अस्ति इति। तर्हि ततः सर्वम् एतद् विश्वस्य किं सर्वं विश्वस्य कृते सूत्ररूपेण एकमेव सूत्रं यथा मालायां
सगळं कुठलेलं. सांगायचं सगळं. तर्हि मूलं तत्त्वमेकमेव तस्य सूत्ररूपेण तस्य यथा माला अस्ति मणि तत्र तथैव तत् सूत्रमस्ति अतः तदेव मूलं ब्रह्मतत्त्वं ततः एव सर्वम् आगच्छति सर्वं तर्हि तस्य विस्तारः कुत्र कुत्र अस्ति कुत्र कुत्र द्रष्टव्यं तदर्थम् अग्रिमे श्लोके वदति कुत्र कुत्र पञ्चमहाभूतानि यत्र यत्र सन्ति तत्र अहमेव अस्मि मत्तेव सर्वम् आगच्छति अहमेव सर्वत्र बीजं तत्र एव एतस्य वृक्षः आगतः सर्वं यद्यत् अहम् अस्मि बलं बुद्धि सर्वम् अहमेव काम इति अपि अहमेव मत्तेव कामः अपि आगच्छति तर्हि सर्वे सात्विका भावः वा राजसः भावः वा तामसः भावः ते सर्वे प्रकृतेः भावः मतेव आगच्छन्ति एतत् सर्वम् उक्त्वा एतत् सर्वं किमर्थं न जानन्ति जनाः तेषां बुद्धिसामर्थ्यं तादृशं नास्ति ते केवलं प्रकृत्याधीनाः सन्ति अतः प्रकृतिविषये एव तेषां चिन्तनं भवति ये सत्यं जानन्ति ज्ञानं येषां भवन्ति ते एतत् माया वा प्रकृतिः अस्ति तस्य तरणं तेषां कृते शक्यमस्ति ये तदर्थं मम पूर्णं ज्ञानम् आवश्यकमस्ति ये मम भजनं कुर्वन्ति कति जनाः कुर्वन्ति सर्वे जनाः कुर्वन्ति किन्तु तत्र चत्वारः प्रकाराः सन्ति असुराः जनाः तु न कुर्वन्ति ते तु भिन्नाः तेषां विषये न वदामि किन्तु ये सुराः ये उत्तमाः जनाः ते मम ये भजनं कुर्वन्ति तेषामपि चत्वारः प्रकाराः सन्ति केचन जनाः आर्ताः सन्ति दुःखिताः सन्ति अतः दुःखनिवारणार्थं मम किमपि तु तेषाम् अपेक्षा अस्ति तेन मम कीर्तनं कुर्वन्ति केचन जनाः किन्तु जिज्ञासा अस्ति ज्ञान किम् अस्ति भगवतः स्वरूपं शास्त्रज्ञः वा इन्वेस्टिगेटर्स् तादृशाः जनाः सन्ति ये शास्त्रज्ञाः वा संशोधकाः तादृशः ते ज्ञानम् इच्छन्ति जिज्ञासवाः ते वा अर्थार्थी किमपि तु इच्छन्ति अतः किन्तु यः केवलं ज्ञानी अस्ति सः उत्तमः भक्तः एते अन्ये सर्वे चत्वारः प्रकाराः उत्तमाः किन्तु तेषु उत्तमः अस्ति यः ज्ञानी अस्ति तेन कारणेन यः करोति सः अन्ये अपि सर्वे सन्ति एव पुनः एतत् सर्वं यदा भवति एतत् ज्ञानम् एकमेव ये ज्ञानिनः सन्ति वा ये प्रथमं पूजनं कुर्वन्ति तर्हि पुनः पुनः तेन तेषां बुद्धिः अपि वर्धिता भवति अन्ते बहूनां जन्मनाम् अन्ते ते जानन्ति कि मम मूलं स्वरूपं ते ज्ञातुं शक्नुवन्ति एतदेव स्वरूपम् अस्ति एतदस्ति तर्हि जनाः किमर्थं भिन्नाः देवताः पूजन्ति तस्य विषयः आगतः एतदेव ब्रह्मतत्त्वं तु एकमेव अस्ति तर्हि तस्य चिन्तनम् अकृत्वा भिन्नाः देवताः किमर्थं पूजन्ति जनाः तस्य विषये अग्रे आगच्छन्ति ये तेषां मनसि कामः अस्ति किमपि तु इच्छन्ति ते पूर्णतया ज्ञानं नास्ति कामः अस्ति तेन एकैकं देवतां ते पूजन्ति एकामेकां देवतां तर्हि तादृशं देवता अपि प्रसन्ना भवति तेषां कृते यत् तेषां कामनापूर्तिं करोति फलं ददाति किन्तु फलाशया तैः कृतमस्ति अतः तत् फलं तु प्राप्यते किन्तु तत् फलं पर्मनेंट नास्ति नित्यं नास्ति तस्य नाशः भवति अनन्तरं तर्हि अनित्यमस्ति तत् फलं नित्यं नास्ति अतः ये जनाः पुनः तेषां कृते नित्यं नास्ति इत्युक्ते तेषां कृते मोक्षप्राप्तिः तु न भवति उत्तमं जन्म प्राप्नुवन्ति सर्वं प्राप्नुवन्ति ये यस्य कामना आसीत् तत् सर्वं प्राप्यते किन्तु मोक्षप्राप्तिः न भवति अकर्म न भवति तर्हि एतत् सर्वं ज्ञात्वापि ते किमर्थं कुर्वन्ति तर्हि भगवान् वदति एतत् सर्वं सुलभं नास्ति किमर्थं ते तादृशं कुर्वन्ति तेषां ज्ञानं तादृशं नास्ति ते मम यत् यथार्थस्वरूपम् अस्ति ते सर्वे न जानन्ति
सर्वेषां कृते एतत् सुलभमेव नास्ति। ते अतः ते मूढाः जनाः ते न जानन्ति, अतः ते तादृशं कुर्वन्ति। किन्तु मम स्वरूपम् अहं तु सर्वान् जानामि, किन्तु मम ज्ञानं सर्वेषां कृते नास्ति। अहं सर्वान् द्रष्टुं शक्नोमि, अहं सर्वे मम मत् एव आगताः, अतः अहं सर्वेषाम् अहं ज्ञातुं शक्नोमि, अहं सर्वं कर्तुं शक्नोमि, किन्तु ते न कुर्वन्ति। सर्वेषां कृते एतत् अशक्यमस्ति। किन्तु ये जनाः तादृशं प्रयत्नं कुर्वन्ति ते ज्ञानिनः जनाः मम प्राप्तिं कर्तुं शक्नुवन्ति इति। अतः ये अन्ते अन्ते ते ये बहु प्रयत्नं कृत्वा ज्ञानप्राप्ति येषां भवन्ति ते मम यत् यथार्थं स्वरूपमस्ति इत्युक्ते सर्वत्र अभिभूतम् अधिदैवम् अधियज्ञम् एतत् सर्वम् अहमेव अस्मि इति ये अन्तकाले पश्यन्ति तेषां कृते मोक्षप्राप्तिः भवति इति 7मे अध्याये उक्तमस्ति। तर्हि ज्ञानविज्ञानविषये एषः अध्यायः। अस्तु, सम्यक्, भवती अपि सम्यक् उक्तवती। धन्यवादः। इदानीं नवमः अभवत्, 8माध्यायः कोऽपि वक्तुम् इच्छति वा? अत्र न स्थापितं केनापि। अस्तु, तर्हि 11 अध्यायः सुलभा भगिनी। महोदय, हा, अष्टमे अध्याये तु अहं वदिष्यामि, किन्तु इदानीं सम्भाषणवर्गः अस्ति, हा, तर्हि मम वर्गात् पश्चात् अहं वदिष्यामि। अस्तु अस्तु, भवतु। अष्टमे अध्यायविषये। अस्तु, धन्यवादः धन्यवादः। इदानीम् 11 अध्यायः सुलभा भगिनी। 11 अध्याय। अर्जुनेन 10मे अध्याये भगवान् श्रीकृष्णस्य विभूतिरूपं दृश्यते। मदनुग्रह यत् परमगुह्य अध्यात्मविषयं त्वया उक्तं तेन अयं मम मोह विगतः। त्वम् उत्पत्तिलय कृत्वा अलिप्त आसीत्। अर्जुन अवदत्, हे ईश्वरा, तव आत्मानम् एतत् रूपं द्रष्टुम् इच्छामि। अर्जुनः श्रीकृष्णस्य अनन्यभक्तः आसीत्। परम प्रिय अर्जुनस्य श्रीकृष्णेन श्रीकृष्णेन दिव्य दृष्टि ददाति। श्रीकृष्ण अवदत्, हे पार्थ, मम नानाविधान नानावर्णानुकृतीनि दिव्यानि रूपाणि पश्य। हे भारत, आदित्यान् वसून् रुद्रन् अश्विनो मरुतः पश्य। सर्वचराचर समग्रपि भुवनं पश्य। श्रीकृष्णस्य शरीरे स्थित शंकरं ब्रह्म बहवः ऋषया नानाभूतानि अर्जुनेन पश्यति, किन्तु तव मूलं मध्यमम् अन्तं वा ज्ञातुं न शक्नोति। श्रीकृष्णस्य अनंत वक्त्राणि हस्तानि सन्ति। सूर्यचन्द्रो तस्य नयनं स्त। तव मुखेषु तत्मुखेषु जाज्वल्यमान अग्नि भासते। मुनयः यः श्रद्धा त्वं प्रशस्ति। अनेक वक्त्र नयनम् अनेकाद्भुत दर्शनम् अनेक दिव्याभरणम् युधम् दिव्यमालाम्बरधरम् दिव्यगन्धानुलेपनम् अनन्तं विश्वतोमुखं देवम् अपश्यत्। यदि दिवि सूर्यसहस्रस्य युगपत् उत्थिता भवेत्, सः विश्वरूप परमात्मस्य भासः सदृशी स्यात्। अनेक बाहुधर वक्त्र नेत्रं सर्वतः अनंत रूपं त्वाम् अर्जुनेन पश्यन्ति। केचित् भीता तव नामजप गृह्णन्ति। महर्षि सिद्धा श्रीकृष्णस्य गुणगान करोति।
सर्वेपि कौरवाः अनेषां नृपाणां भीष्मः कर्णः बहुवा योधमुख्या नरलोकवीराः मुखेन प्रविशन्ति। भगवान् उवाच अहं कालस्मि। द्रोण भीम जयद्रथ कर्ण तथा अनेक वीरा मया पूर्वमेव निहता। सव्यसाची त्वम् उत्तिष्ठ युद्धस्य सर्वा मया पूर्वमेव निहता त्वं निमित्तमात्र भव। अर्जुनः विस्मयचकितं भूत्वा अवदत् हे महात्मन् द्यावा पृथिवो इदम् अन्तरं च सर्वदिशा त्वया एकेन हि व्याप्तम्। त्वं बहुवक्त्र नेत्रं बहुबाहुरूपादं बहु उदरं दृष्ट्वा लोकाः प्रव्यथिताः तथा अहमपि। यथा पतङ्गनाशाय समृद्धवेगा प्रदीप्तया ज्वलनं विशन्ति तथा एव लोकाः अपि नाशाय समृद्धवेगा तव वक्त्राणि विशन्ति। अर्जुन अवदत् वायु यम अग्नि वरुण चंद्रमा प्रजापति त्वम् आसीत्। हे अनंत वीर्य पुरस्तात् अथ पृष्ठतः नमः। तव इव महिमानम् अजानता सखा इति मत्वा प्रणयेन वा प्रमादात् अपि मया हे कृष्ण यादव सखे यत् युक्तम् आवासार्थम् असत्कृतम् असि अतः त्वाम् अहं क्षामये। तस्मात् अहं प्रणम्य प्रसादये। हे देव पिता इव पुत्रस्य सखा सख्यु प्रिय इव प्रियायाः सोढुमर्हसि। तच्चतुर्भुज विष्णुरूप मे दर्शय। हे देवेश प्रसीद। अहं तया एत किरीटिनं गदिनं चक्रास्तं तं द्रष्टुम् इच्छामि। श्रीकृष्णेन स्वयं रूप पुनः दर्शयामास। तेन रूपं वीक्ष्य अर्जुनस्य चेता प्रसन्नं यः तपसा न दानेन न यज्ञेन मम रूपं द्रष्टुं न शक्नोति इति भगवान् उवाच। अहम् अनन्यया भक्ता तु एवंविधं तत्त्वेन ज्ञानं द्रष्टुं च प्रवेष्टुं च शक्यः। श्रीकृष्णः अवदत् यः पुरुषः मत्परं मद्भक्तः संगवर्जितः सर्वभूतेषु निर्वैरः स माम् उपगच्छति। क्षम्यताम् एकनिमिष। अस्तु सम्यक्। एकादशी अध्याये अधिकं चिन्तनं तत्त्वज्ञानम् अधिकं तु नास्ति। तत्र वर्णनमेव अस्ति अधिकं। सम्यक् कृतवती। तत्र मूलं किम् अस्ति प्रथमं किञ्चित् भगवान् यद्यत् आदौ उक्तवान् तस्य एव दृढीकरणं करोति। तत्र अहमेव सर्वत्र अस्मि मम ब्रह्मतत्त्वं। दशमे अध्याये तत्र भगवता यद् मूलं स्वरूपमस्ति तद् निर्गुणमस्ति तस्य चिन्तनं कथं शक्यं सर्वेषां कृते कुत्र द्रष्टव्यं किमपि तु। अतः प्रतीकरूपेण मम दर्शनं कुत्र कुत्र भवति इति भगवान् दशमे अध्याये वदति। तत् अर्जुनः प्रथमं तु श्रोतुम् इच्छति कुत्र कुत्र मया द्रष्टव्यं भगवता स्वरूपं। तदर्थं तत्र विभूतियोगः इति अस्ति। तत्र अत्र पश्यतु इति सर्वं तत्र वर्णनम् अस्ति। किन्तु अन्ते तु पुनः भगवान् वदति एतत् सर्वम् उक्त्वा अपि अहम् एकेन अंशेन सर्वत्र व्याप्तः अस्मि। केवलम् एतानि उदाहरणानि केवलम् उदाहरणार्थमिति उक्तमस्ति किन्तु सर्वत्र अहमेव अस्मि। तर्हि केवलं तत्र यानि उदाहरणानि 20 वा 25 उदाहरणानि दत्तानि सन्ति तानि केवलं प्रतीकरूपेण केवलम् उदाहरणरूपेण एव दत्तमस्ति। मम स्वरूपं तु सर्वत्र अस्ति। एतत् महत्त्वपूर्णमस्ति। एतत् सर्वम् अन्ते यदा वदति
दशमे अध्याये अनन्तरं एतत् सर्वं दृष्ट्वा अर्जुनस्य मनसि पुनः तत् स्वरूपं द्रष्टुम् इच्छा भवति। केवलं प्रथमं श्रोतुम् इच्छा आसीत्, तत् श्रुतवान् तस्य स्वरूपम्, अनन्तरं तस्य प्रत्यक्षदर्शनम् इच्छति अर्जुनः। अतः सः वदति कि भवतः स्वरूपं दर्शयतु कृपया। तर्हि मम यदि अहं भवान् अहम् अर्हः अस्मि इति भवान् चिन्तयति तर्हि मम कृते एतत् सर्वं तु दर्शयतु इति तथा अर्जुनः वदति। तदा भगवान् साक्षात् दर्शयति, किन्तु अर्जुनः द्रष्टुं तु न शक्नोति सामान्यदृष्ट्या। अतः भगवान् प्रथमं तु न जानाति एतत्, किन्तु अर्जुनस्य प्रतिस्पन्दा एव नास्ति इति दृष्ट्वा भगवान् ज्ञातुं शक्नोति, अरे एषः कथं द्रष्टुं शक्नोति, एतस्य दृष्टिः तु तादृशी नास्ति, अतः दिव्यदृष्टिः आवश्यकी अस्ति। अतः अनन्तरं भगवान् तस्य कृते दिव्यदृष्टिं ददाति, अनन्तरं सः द्रष्टुं शक्नोति। तर्हि तत् केवलं अर्जुनः यद् द्रष्टुं शक्नोति तस्य तत्तु अवर्णनीयमस्ति, अचिन्त्यमस्ति, तस्य वर्णनं कथं शक्यमस्ति। अतः अत्र यद्यत् वर्णनं कृतमस्ति तत् ईदृशं स्यात् ईदृशं स्यात् तादृशम् एतत् केवलं फैंटसी अस्ति, चिन्तनमस्ति। तादृशम् एतत् सर्वत्र मुखानि, सर्वत्र हस्तानि, सर्वत्र एतत् तादृशं केवलं वर्णनम् अस्ति। तत् वर्णनं साक्षात् वर्णनं तु अशक्यं, तस्य केवलं विचिन्त्य तादृशं कीदृशं स्यात् तथैव एतत् वर्णनम् अस्ति। अतः तत् सर्वं दृष्ट्वा तत् वर्णनं तु अस्ति, सर्वं भवती सम्यक् कृतवती तत् वर्णनम्। अनन्तरं भगवान् सर्वत्र तत् वदति कि एतत् तु सर्वं अर्जुनः तु भयभीतः भवति, एतत् द्रष्टुं न शक्नोति, एतत् सर्वं तु पश्यति। तर्हि तदा अर्जुनः वदति, अरे भगवतः स्वरूपं तु कीदृशमस्ति, भवान् तु कियान् महान्, अहं तु न जानामि, अहं तु केवलं भवन्तं मम मित्रं सखा इति एव, भवतः महत्त्वम् अहं पूर्णतया न जानामि स्म। अतः मित्रस्य भावनेन, सखा भावनेन एव भवतः कृते वर्तनं कृतवान् इति अयोग्यम् इति, तदर्थं क्षमस्व मे। तर्हि किन्तु अर्जुनः यद् रूपं सः दृष्टवान् तदपि द्रष्टुं तु न शक्नोति, भयभीतः भवति। तर्हि सः वदति, मम कृते भवतः यत् सगुण सौम्यं रूपम् अस्ति तदेव दर्शयतु इति। अतः अर्जुनः श्रीकृष्णः पुनरेकवारं सगुणरूपं दर्शयति। यत् तस्य निर्गुणं मूलं स्वरूपं यथार्थं स्वरूपम् अस्ति तत् न दर्शयति, तद् द्रष्टुं कोऽपि न शक्नोति। अर्जुनस्यैव वीरः पुरुषः अपि भयभीतः भवति, तर्हि अस्माकं किं, तर्हि अस्माकं कृते अस्माकं भाग्यम् अस्ति, वयं द्रष्टुं न शक्नुमः इति सर्वं अस्ति तत्र। तर्हि एतत् भगवान् अन्ते किं वदति, एतत् मम मूलं स्वरूपम् अस्ति, तत् द्रष्टुं कोऽपि न शक्नोति। अतः तदर्थं किम् आवश्यकमस्ति, यः कोऽपि द्रष्टुम् इच्छति तस्य कृते केवलं भक्ति एव आवश्यकी अस्ति। भक्ति इत्युक्ते श्रद्धा। साक्षात् द्रष्टुं न शक्नुवन्ति, यथा अस्माकं शास्त्रज्ञाः वा ये संशोधकाः संशोधनं कृत्वा पेपर् पब्लिश् कुर्वन्ति, रिसर्च् कृत्वा, तादृशं जनाः तेषां किमस्ति यत् अहं द्रष्टुं शक्नोमि, मम ऑब्जर्वेशन्स् सन्ति, ते एव योग्याः। तादृशी दृष्टि अत्र न आवश्यकी, अत्र भक्ति आवश्यकी, अत्र श्रद्धा आवश्यकी। अहं द्रष्टुं न शक्नोमि, किन्तु तत्र श्रद्धा भक्ति आवश्यकी अस्ति। येषां तादृशी भक्ति वा श्रद्धा अस्ति ते एव चिन्तनं कृत्वा द्रष्टुं शक्नुवन्ति अन्येषां कृते तत् अशक्यम् इति भगवान् वदति। अतः अनन्या भक्ति अपि आवश्यकी, न केवलं भक्ति, अनन्या भक्ति आवश्यकी।
तर्हि तादृशम् अनन्या भक्तिं कृत्वा तदर्थं पुनः हरिदासस्य कथा मूलपदे आगच्छति किं तदर्थं मत्कर्म करोतु एतत् सर्वं मत्कर्म कृत् भवतु इत्युक्ते अन्तिमे श्लोके मत्कर्म कृत् भवतु इत्युक्ते कर्मयोगम् आचरयतु यद्यद् नियतं कर्म भवतः कृते दत्तमस्ति तत् कर्म भवान् मम कृते करोतु भगवता दत्तं भगवतः कृते इति मत्कर्म कृत् भवतु तेन तदर्थं भक्ति आवश्यकी अस्ति तदर्थं ज्ञानमपि आवश्यकमस्ति तर्हि ज्ञानमूलकं भक्तिप्रधानं कर्मयोगः आचरणीयः इति पुनः अन्तिमः आदेशः वा अन्तिमः किं धातव्यम् अन्तिमश्लोकतः एतदेव धातव्यं मत्कर्म कृत् मद्भक्तः संगवर्जितः फलाशां त्यक्त्वा संगवर्जितः निर्वैरः भूत्वा सर्वभूतेषु समबुद्धि यदा समबुद्धि भूत्वा यदि मम पूजनं करिष्यसि करोति भवान् तर्हि माम् एव एति इत्युक्ते तेन एव मोक्षप्राप्तिः भवति तदर्थं निष्कामकर्मयोगः फलाशां त्यक्त्वा एतत् एषः आवश्यकः कर्मयोगः आवश्यकः मत्कर्म कृत् भवतु इति अन्तिमः आदेशः अस्तु अग्रे 12 कः अस्ति 12 नमो नमः आचार्य। नमो नमः आचार्य। 12 भगवद्गीतायां सांख्ययोगः कर्मयोगः भक्तियोगः च विषयः उपवर्णितः अस्ति। विश्वरूपदर्शनयोग नाम 11 अध्याये अन्तिमे श्लोके भगवान् उपदिशति ये भक्ताः निस्सङ्गः निर्वैरः च भूत्वा भगवतः सगुणरूपस्य अनन्यया भक्ति करोति कुर्वन्ति ते मद्भक्ताः मां याति इति। तच्छ्रुत्वा भक्तेषु सगुणः उपासकः वा निर्गुणः उपासकः श्रेष्ठः इति अर्जुनस्य प्रश्नः। तदा भगवान् एवम् उत्तरयति ये भक्ताः मम सगुणरूपस्य पूजनं कुर्वन्ति ये मयि मनः समर्प्य माम् उपासते ते उत्तमाः सन्ति। ये इन्द्रियाणां नियम्य सर्वभूतहिते रताः निर्गुण उपासकाः माम् एव प्राप्नुवन्ति किन्तु तेषां क्लेशः अधिकतरः अस्ति। ये सर्वाणि कर्माणि मयि समर्प्य अनन्येन योगेन मां भजन्ते तेषां मृत्युसंसारसागरात् अहं शीघ्रम् उद्धारं करोमि। एवं प्रतिपाद्य भगवान् अर्जुनं पुनः भक्तेः उपायान् उपदिशति। मयि एव चित्तं स्थापय बुद्धिं निवेशय अतः ऊर्ध्वं मयि एव निवसिष्यसि अत्र न संशयः। यदि मयि निश्चलं चित्तं स्थापयितुं न शक्नोषि तर्हि अभ्यासयोगेन मां प्राप्तुम् इच्छ। तत् अपि यदि न शक्नोषि तर्हि सर्वदा माम् उद्दिश्य सर्वाणि कर्माणि आचर। तादृशं कर्माचरणम् अपि यदि कठिनं मन्यसे तर्हि सर्वकर्मफलत्यागं कुरु। अभ्यासात् हि ज्ञानं श्रेयः अस्ति। ज्ञानात् ध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागः श्रेष्ठः अस्ति। त्यागात् अनन्तरं शान्तिः अस्ति। अतः सर्वकर्मफलत्यागं कुरु इति। एवं प्रकारेण निष्कामकर्मयोगम् आचर। अग्रे भगवान् प्रियभक्तस्य
लक्षणानि त्रयोदशतः नवदशतमं श्लोकतः वर्णितानि। तेषां मुख्यानि लक्षणानि निर्वैरः, स्निग्धः, निरहङ्कारः, क्षमी, तितिक्षु, समाहितचित्तः, स्थिरबुद्धिः, मयि निवेशितचित्तवृत्तिः इति। ये तु श्रद्धावन्तः इमं धर्मम् अनुसरन्ति, श्रद्धया भगवन्तं पूजयन्ति, ते भक्ताः भगवतः अतीव प्रियाः। अस्मिन् अध्याये परमात्मनः श्रेष्ठत्वं तथा अनन्यया